अथ तृतीयं दशकम् पठन्तो नामानि प्रमदभरसिन्धौ निपतिताः स्मरन्तो रूपं ते वरदकथयन्तो गुणकथाः चरन्तो ये भक्तास्त्वयि खलु रमन्ते परममून् अहं धन्यान् मन्ये समधिगतसर्वाभिलषितान् गदक्लिष्टं कष्टं तव चरणसेवारसभरेऽप्यनासक्तं चित्तं भवति बत विष्णो कुरुदयां भवत्पादां भोजस्मरणरसिको नामनिवहान् अहं गायं गायम् कुहच विवत्स्यामि विजने कृपा ते जाता चेत् किमिव न हि लभ्यं तनुभृता मदीयक्लेशौघप्रशमनदशा नाम कियती न के के लोकेऽस्मिन् अनिशमयि भवद्भक्ता मुक्ताः सुखगतिमसक्ताः विदधते मुनि प्रौढारूढा जगति खलु गूढात्मगतयः भवत्पादाम्भोज स्मरणविरुजो नारदमुखाः चरन्तीशस्वैरं सततपरिनिर्भात परचित्सदानन्दद्वैतप्रसर परिमग्नाः किमपरम् भवद्भक्तिपीता भावत भवतु मम सैव प्रशमये दशेषक्लेशोऽघम् न खलु हृदि कणिका न चेद् व्यासस्योक्तिस्तव च वचनं नैगवचः भवेन्मिथ्या रथ्या पुरुषवचनप्रायमखिलम् भवद्भक्तिस्तावत् प्रमुखमधुरा त्वद्गुणरसात् किमप्यारूढा दखिलपरितापप्रशमनी पुनश्चान्ते स्वान्ते विमलपरिबोधोदयमिलन्महानन्दाद्वैतं दिशति किमतः प्रार्थ्यमपरं विधूय क्लेशान्मे कुरुचरणयुग्मं धृतरसं भवत्क्षेत्रप्राप्तौ करमपि च ते पूजनविधौ भवन्मूर्त्यालोकेनयनमथते पादतुलसी परिघ्राणे घ्राणं श्रवणमपि ते चारुचरिते। प्रभूताधिव्याधिप्रसभचलिते वामकहृदि त्वदीयं तद्रूपं परमरसचिद्रूपमुदयात् उदञ्चद्रोमाञ्चो गलितबहुहर्षाश्रुनिवहः यथा विस्मर्यासं दुरुपशमपीडा परिभवान् मरुद्गेहाधीश त्वयि खलु पराञ्चोऽपि सुखिनः भवत्स्नेही सोऽहं सुबहु परितप्ये च किमिदम् अकीर्तिस्ते मा भूद्वरदगदभारं प्रशमयन् भवद्भक्तो सं झटिति कुरु मां कं सदमन किमुक्तैर्भूयोऽभिस्तव हि करुणा यावदुदियादहं तावद्देव प्रहितविविधार्थप्रलपितः क्लिप्ते पादे वरदतवनेष्यामि दिवसान् यथाशक्तिव्यक्तं नतिनुतिनिषेवा विरचयन् श्रीहरये नमः